छिन्न अनंत चिन्मात्रमूर्तये स्वानुभूत्यैकमानाय नमः शान्ताय तेजसे। हरि ओम्। श्रूयते वा? ओम ओम श्रूयते, सम्यक् रूपेण श्रूयते। मध्ये ओम श्रूयते। कर्तनम् अभवत्। ध्वनि श्रूयते। अस्तु, सर्वेभ्यो नमांसि। यथा भवद्भिः ज्ञायते एव, संस्कृत शिक्षणस्य या विधा सञ्चाल्यते संस्थानेन, तस्याम् ऑनलाइन संस्कृत शिक्षणे प्रतिमासम् अध्येतॄणाम् उत्साहवर्धनाय प्रेरणासत्रम् आयोज्यते। अद्य विद्वन् व्याख्यान कार्यक्रमस्य अन्तर्गतं मुख्य अतिथीनां पाथेयं प्राप्नुमः। अतः वयं परमविदुषां चिरपरिचितानां श्रीमतां मनीषदीक्षितमहाभागानां पाथेयं प्राप्स्यामः। तस्मात् पूर्वं भारतीयपरम्परायाः अनुपालनं कुर्वती अहं प्रारम्भार्थम् ईशवन्दनायै निवेदयामि यत् शशाङ्कमहोदय सरस्वतीवन्दनां प्रस्तौतु। नमो नमः महोदय। शशाङ्क सर्वेभ्यो नमो नमः। या कुन्देन्दु तुषारहार धवला, या शुभ्रवस्त्राविता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्मज्योत शंकर प्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापः। शुक्लां ब्रह्मविचार पुस्तकधारिणीम् अभयदां जाड्यान्तकारापहां। हस्ते स्फटिकं मालिकां बिदधतीं, पद्मासनीं संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदां। नमो नमः महोदय। अग्रे अतिथीनां परिचयं स्वागतं च कारयितुम् अहं डॉक्टर श्वेता बरनवाल भगिनीम् आह्वयामि। कृपया स्वागतं। ओम शिरसि धृतसुरापगे स्मरारो, अरुणमुखेन्दुरुचिर्गिरीन्द्रपुत्रे, अथ चरणयुगानते स्वकान्ते, स्मितशिरसा भवतोऽस्तु भूतिहेतु। ओम परमात्मने नमः। पूर्वं तु धन्यवादः महोदयाय अवसरं प्रदानाय। उत्तरप्रदेश संस्कृत संस्थान द्वारा भाषा विभाग उत्तर प्रदेश द्वारा च सञ्चाल्यमानायाः ऑनलाइन संस्कृत भाषा शिक्षण कक्षायाः अस्मिन् प्रेरणा सत्रे भवतां सर्वे अस्मिन् प्रेरणा सत्रे मुख्यवक्तृत्वेन
मुख्यवक्तृत्वेन अतिथित्वेन च समागतानां श्री मनीष दीक्षित महोदयानां मम पक्षतः उत्तर प्रदेश संस्कृत संस्थान पक्षतश्च हार्दं स्वागतम् अभिनन्दनं च। इमे महोदयाः साम्प्रतं देहली सर्वकारस्य वरिष्ठ संस्कृत अध्यापक पदम् अलङ्कुर्वाणाः सन्ति। इमे संस्कृत भारती देहली प्रान्त शिक्षण सदस्यरूपेण अपि सन्ति। स्वर्णपदक लब्धारः इमे महोदया उत्तर प्रदेश संस्कृत संस्थाने उत्कर्ष क्लासेस जोधपुरे राष्ट्रीय संस्कृत संस्थाने च शिक्षक प्रशिक्षक रूपेण कार्यं कृतवन्तः। लखनऊ वाराणसी कर्णपुर प्रयागराज मथुरा राजस्थान हरियाणा देहली इत्यादि स्थानेषु संस्कृत परिवार माध्यमेन इमे महोदयाः संयुक्ताः सन्ति। पुनश्च एकवारम् एतेषां महोदयानाम् अस्मिन् प्रेरणासत्रे हार्दं स्वागतम् अभिनन्दनं च। अस्मिन् एव स्वागतक्रमे उत्तर प्रदेश संस्कृत संस्थानस्य प्रशासन निदेशक श्री विनय श्रीवास्तव महोदयानां प्रशासनाधिकारी श्री जितेंद्र महोदयानां पर्यवेक्षकः श्री भगवान चौहान महोदयानां प्रशिक्षण समन्वयक प्रमुख प्रशिक्षण समन्वयक प्रमुख श्री सुधीष्ट कुमार मिश्र महोदयानां प्रशिक्षण समन्वयक श्री धीरज मैठाणी महोदयानां श्री दिव्यरंजन महोदयानां सुश्री राधा महोदयानां च हार्दं स्वागतम् अभिनन्दनं च। एतस्मिन् एव क्रमे अस्यां योजनायां संलग्नानां उत्तर प्रदेशस्य प्रशिक्षकाणां अस्य कार्यक्रमस्य प्राणभूत प्रशिक्षूणां च हार्दं स्वागतम् अभिनन्दनं च। येन माध्यमेन एतादृशं सत्रं प्राप्तं तस्य उत्तर प्रदेश संस्कृत संस्थानस्य विषये किञ्चित् विवक्ष्यामि। अनेन संस्थान माध्यमेन बहव्यः योजनाः सञ्चाल्यन्ते यथा पौरोहित्य ज्योतिष योग संस्कृत भाषा शिक्षण कक्षा इत्यादयः। उत्तर प्रदेश लोक सेवा आयोगस्य कृते अपि निःशुल्कं सज्जता कार्यते अनेन संस्थानेन। प्रायशः अनेन अस्य संस्थानस्य माध्यमेन बहवः प्रशिक्षवः लाभं स्वीकृतवन्तः, इतः संस्कृतं पठितवन्तः, प्रमाणपत्रं च लब्धवन्तः। 5 वर्षेभ्यः इयं योजना प्रायशः ऑनलाइन माध्यमेन सञ्चाल्यमाना वर्तते। अधिकं न उक्त्वा एकम् उक्तिं स्मरामि, क्षिप्रम् अक्रियमाणस्य कालः पिबति तद्रसम्। अतः स्वकीयं वाणीम् अत्रैव विरम्य पुनश्च अत्र उपस्थितानां भवतां सर्वेषाम् एतस्मिन् प्रेरणासत्रे हार्दं स्वागतं व्याहृत्य स्वकीयं वचांसि विरमामि। नमो नमः। अस्तु, किरण यादव महोदय उपस्थिता अस्ति। किरण यादव महोदय। आं महोदय, सुप्रभातं। राधे राधे। हाँ, कृपया। सर्वत्र नमो नमः। राधे राधे। हाँ। अतिथि देवतानां स्वागतं करोमि। अतिथि देवतानां स्वागतं करोमि। स्वागतं करोमि अभिनन्दनं करोमि। स्वागतं करोमि अभिनन्दनं करोमि। अतिथि देवतानां स्वागतं करोमि। संसारे जयकारं भवति यत् पश्यत् गुणगानं भवति। संसारे जयकारं भवति यत् पश्यत् गुणगानं भवति।
आद्यमहमपि सम्मानं करोमि अतिथिदेवतानां स्वागतं करोमि स्वागतं करोमि अभिनन्दनं करोमि स्वागतं करोमि अभिनन्दनं करोमि अतिथिदेवतानां स्वागतं करोमि मम अन्तःकरणे भव अस्ति मम मुख किञ्चित् शब्दः नास्ति मम अन्तःकरणे भव अस्ति मम मुख किञ्चित् शब्दः नास्ति केवलं अहं मम माल्यार्पणं करोमि देवतानां स्वागतं करोमि स्वागतं करोमि अभिनन्दनं करोमि मम देशे अतिथिदेवो भव उक्तिम् अतिपरिसिद्धम् मम देशे अतिथिदेवो भव उक्तिम् अतिपरिसिद्धम् अत्रैव अहं पुष्पं समर्पयामि अतिथिदेवतानां स्वागतं करोमि स्वागतं करोमि अभिनन्दनं करोमि अतिथिदेवतानां स्वागतं करोमि धन्यवादः महोदय धन्यवादः महोदय। अस्तु। अस्मिन् एव क्रमे अनुभवकथनाय अहं स्वाति भगिनीं निवेदयामि। स्वाति भगिनी, कृपया आगत्य अनुभवकथनं वदतु। नमो नमः सर्वेभ्यः। मम नाम स्वाति। अहं वैद्या अस्मि। इयं कक्षायां विषये मम सखी श्रीमती चन्द्रदेवी मां सूचितवती। पूर्वं तु मम मनसि नाना शङ्काः आसन् यत् संस्कृतभाषा केवलं शास्त्रभाषा अस्ति, मन्त्रोच्चारणार्थं श्लोकपठनपाठनाय केवलम् एषा भाषा अस्ति एवम् अहं चिन्तितवती। संस्कृतभाषा भाषया सम्भाषणं न केवलं कठिनम् अपि तु अशक्यमेव अस्ति इति अहं चिन्तयामि स्म। किन्तु अस्याः कक्षायाः शिक्षिका महोदया अतीव सरलतया मातृभाषया एव सम्भाषणं करोति स्म। अधुना संस्कृतसम्भाषणे सा एव मम प्रेरणास्रोतः अस्ति। तस्याः शिक्षणशैली अतीव सरला रोचका च अस्ति। अहं यावत् पूर्वं केवलम् आधुनिक इत्युक्ते एलोपैथी शास्त्रस्य प्रयोगः रुग्णानाम् उपचारार्थं कृतवती, परन्तु अधुना न केवलं संस्कृतभाषां प्रति मम रुचिः वर्धिता, अपि तु अहम् आयुर्वेदग्रन्थानाम् अर्थः सूक्ष्मतया अवगन्तुं शक्नोमि। रुग्णान् आयुर्वेदोपचारं च ददामि। संस्कृतभाषा केवलं प्राचीनभाषा नास्ति, अपि तु अद्यतनजीवनेऽपि उपयुक्ता भवति इति मया अनुभूतम्। इयं कक्षा मम जीवने विशेषस्थानं प्राप्तवती यत् इदानीं अहम् आत्मविश्वासपूर्वकं संस्कृतेन संवादं कर्तुं समर्था अस्मि। अतः उत्तरप्रदेश संस्कृत संस्थां प्रति मम शिक्षिका महोदयां प्रति च अहं भूरि कृतज्ञा अस्मि। संस्कृतस्य प्रचारं प्रसारं च कर्तुम् अहं दृढसङ्कल्पा अस्मि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः।
धन्यवादः महोदये। अस्तु, अस्मिन्नेव क्रमे अहं गीतं प्रस्तोतुं मनसा सततम् इति गीतं प्रस्तोतुम् अहं स्नेहा आनन्द भगिनीम् आह्वयामि। स्नेहा आनन्द महोदय। नमो नमः। सुप्रभातं। मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं न भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयम्। धन्यवादः। शोभनम्। अस्तु, अस्मिन्नेव क्रमे अनुभवकथनाय स्वातिपौराणि अस्तु एतस्य तु अभवत्। अस्तु, संस्कृतभाषा प्यारी इति एकं गीतम् अस्ति। तन्निमित्तम् अहं किरण यादव महोदयम् अहं निवेदयामि, कृपया प्रस्तौतु गीतम्। आं महोदय। संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी प्रभातअन्तःस्थले प्राणिनां मुखमण्डले प्रभातअन्तःस्थले प्राणिनां मुखमण्डले भाषा महिमायति न्यारी सर्वेषां मे अहम् अनुहारी संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी माता ज्ञानम् दीयते अज्ञानम् अदृश्यते माता ज्ञानम् दीयते अज्ञानम् अदृश्यते ज्ञानं सर्वार्थसन्तहितकारी सर्वेषां मे अहम् अनुहारी संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी येन शरणं गतं कृतं सुस्वागतम् येन शरणं गतं कृतं सुस्वागतम् मातुः शरणं गमनं सुखकारी सर्वेषाम् अहम् अनुहारी संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी माता ज्योतिर्मयी संस्कृत सुखकारी माता ज्योतिर्मयी संस्कृत सुखकारी गुण गायाति गिरिवरधारी संस्कृत माता मम प्यारी सर्वेषाम् अहम् अनुहारी संस्कृत माता मम प्यारी सर्वेषां मे अहम् अनुहारी। धन्यवाद महोदय। बहु सुन्दरं, बहु उत्तमम्। अस्तु, धन्यवादः भगिनी। अग्रे चलामः। इदानीम् अनुभवकथनाय विदुषी भगिनीम् अहं निवेदयामि, कृपया अनुभवकथनम् उक्त्वा स्वानुभवं वदतु। धन्यवाद भगिनी। नमो नमः सर्वेभ्यः। मम नाम विदुषी अस्ति। अहं मुम्बईनगरे निवसामि, परन्तु मम पैतृकगाँव नगरम् अस्ति रामपुरं। बाल्यकालातः संस्कृतं पठितुम् इच्छति स्म, परन्तु अत्र मुम्बईनगरे किमपि शिक्षकाः न मिलितवान्। अतः अधुना अहं
आदरणीय मुख्यमंत्री योगी महाराजस्य कारणेन अहं संस्कृतं मम इच्छा सम्पन्ना भवति। अतः अहं मुख्यमंत्री श्री योगी महाराजस्य धन्यवादं दास्यामि। एकं वारं पुनः सर्वेभ्यः नमो नमः। धन्यवादः। हा, अस्तु, बहुशः धन्यवादः अनुभवकथनाय। इदानीम् अहं हिमानी महोदयां निवेदयामि आगत्य होलिकोत्सवस्य विषये किमपि सा वक्तुम् इच्छति, कृपया सा प्रस्तुयात्। सर्वेभ्यः नमो नमः। मम नाम हिमानी चौधरी। अहं मेरठ नगरे निवसामि। अद्य अहं होलिकापर्वस्य उपरि किञ्चित् सूचनां दातुम् इच्छामि। होलिका वसंत ऋतौ आचरितः भारतीय-नेपाली जनानाम् एकः महत्वपूर्णः उत्सवः अस्ति। अयम् उत्सवः हिन्दुपञ्चाङ्ग अनुसारेण फाल्गुन मासस्य पूर्णिमादिने आचर्यन्ते। होलिका पर्वः वर्णानां सुखानां च पर्वः अस्ति। होलिका दहन पर्वः असत्यस्य उपरि सत्यस्य विजयस्य प्रतीकः अस्ति, यत् प्रह्लादस्य भक्तेः एवं च भगवान् विष्णोः कृपायाः च प्रतीकम् अस्ति। कञ्चन जनाः होलीपर्वं राधाकृष्णयोः प्रेम-स्नेहोः प्रतीकरूपे अपि मन्यन्ते। वृन्दावने होलिकोत्सवः अतीव विशेषरूपेण आचर्यन्ते। अत्र पुष्पं, लड्डुकं, मोदकं, लट्मार, होलिकोत्सवः इत्यादयः अद्वितीयाः कार्यक्रमाः अद्वितीयाः कार्यक्रमाः आयोजिताः भवन्ति, ये ब्रज संस्कृतेः भागाः सन्ति। काश्याम् अपि होलीपर्वः सम्पूर्ण 6 दिनानि यावत् आचर्यन्ते। बाबा काशी विश्वनाथ माता पार्वत्योः विवाह समारोहस्यः अनन्तरं विश्वनाथ मन्दिरे रङ्गोत्सवः भवति। परदिने मणिकर्णिकाः हरिश्चन्द्रयोः अवघट्योः च मसान होलिका पर्व आयोज्यते। मसान होलिका पर्वे अघोर्याः साधवाः च चिताभस्मेन होलिकाम् आचर्यन्ते। एतेन प्रकारेण भारतीय-नेपाली जनयोः आनन्देन होलिका पर्वं क्रीडन्ति, आचर्यन्ते च। एकं वारं पुनः सर्वेभ्यः नमो नमः। जयतु संस्कृतं, जयतु भारतं। पठतु संस्कृतं, वदतु संस्कृतं, प्रसारयतु संस्कृतं। धन्यवादः। पूर्वं तु वयं होलिकोत्सवस्य आयोजनं कुर्मः। चलतु, धन्यवादः। बहु शोभनं, बहु सुन्दरतया भवती प्रस्तुतवती। अस्तु, अस्मिन्नेव क्रमे अहम् एकं गीतमस्ति, शूरा वयं धीरा वयं इति गीतनिमित्तम् अहं वैष्णवी भगिनीम् अहं निवेदयामि। कृपया वैष्णवी भगिनी गीतं प्रस्तौतु। हरि ओं, नमो नमः सर्वेभ्यः। शूरा वयं धीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां
दृढमानसा दृढमानसा गतलालसा प्रियसाहसा सततम् जनसेवका अतिभावुका शुभचिन्तका नियतम् शूरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां धनकामना सुखवासना न च वञ्चना हृदये ऊर्जस्वला वर्चस्वला अतिनिश्चला विजये शूरा वयम् गतभीतयो धृतनीतयो दृढशक्तयो निखिला यामो वयम् समराङ्गणम् विजयार्थिनो बाला शूरा वयम् जगदीश हे परमेश हे सकलेश हे भगवन् जय मङ्गलम् परमोज्ज्वलम् नो देहि हे भगवन् शूरा वयं वीरा वयं सुतरां गुणशालिनो बलशालिनो जयगामिनो नितरां जयगामिनो नितराम्। धन्यवादः। बहु शोभनं, बहु सुन्दरतया एतत् यदा एतत् गीतं भवति चेत् तदा वयम् अनुभवामः वयं सुन्दराः। चलतु, बहु सुन्दरम्। अस्तु, इदानीम् अहं विद्वन् व्याख्याने मुख्य अतिथिरूपेण आगतानां मनीष दीक्षित महाभागानां स्वागतम् अभिनन्दनं च करोमि। सम्प्रति एते महोदयाः देहल्यां वरिष्ठशिक्षकपदम् अलङ्कुर्वन्ति संस्कृतभाषां प्रति महतीं रुचिम् आददति। अधुना अहं मनीष दीक्षित महोदयं प्रार्थये यत् भवन्तः स्वीयै आशीर्वचोभिः अस्मान् अभिषिञ्चतु इति। सर्वेभ्यः नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं करोमि। एवञ्च उत्तर प्रदेश संस्कृत संस्थानस्य संस्कृत भाषा विभागस्य सार्धम् एव अस्य सत्रस्य ये संचालकाः सन्ति श्रीमन्तः हरिश्चन्द्र महोदयाः, डॉक्टर श्वेता वर्णवाल भगिन्याः, सविता मौर्य महोदयायाः, अनीता वर्मा महोदयायाः, महेन्द्र मिश्र महोदयानां हार्दिकं धन्यवादं ज्ञापयामि। यत्
अद्य एते माम् अवसरं दत्तवन्तः, कल्पितवन्तः यत् अहं भवद्भिः सार्धं चर्चां कर्तुम् उपस्थितोऽस्मि। वस्तुतः अत्र कोऽपि उद्बोधनम् इत्यादिकं नास्ति, बौद्धिकम् इत्यादिकं नास्ति, केवलं चर्चाम् अस्ति। वयं चर्चां कर्तुम् अत्र उपस्थिताः स्मः। भवन्तः सर्वे प्रयासेन संस्कृतभाषाः रताः सन्ति एव। अधुना गीतानि अपि अहं शृणोमि स्म। अनुभव कथनं ये कृतवन्तः तेषाम् अनुभव कथनमपि वयं श्रुतवन्तः। यथा स्वाति महोदया वदन्ती आसीत् कि तस्याः चिन्तनम् आसीत् पूर्वं कि संस्कृत केवलं मन्त्रोच्चारस्य भाषा अस्ति। सम्भाषणं न केवलं कठिनम् अपि तु अशक्यम् आसीत्। तस्याः मनसि तादृशं चिन्तनम् आसीत्। किन्तु अधुना उत्तरप्रदेश संस्कृत संस्थानेन सञ्चाल्यमानायाम् अस्यां विस्तृत योजनायां यः संस्कृत अनुरागिणां कृते एकम् अवसरं कल्पितवन्तः, तस्य अवसरस्य वयं सर्वे अधुना केवलम् उत्तरप्रदेशे एव न, भारतदेशे एव न, अपि तु समग्रे विश्वतः अपि अत्र ये संस्कृत भाषां ज्ञातुं, संस्कृत भाषां श्रोतुं अधुना ध्वनिः आगच्छति? आं महोदय, ध्वनिः आगच्छति? आयाति। अस्तु अस्तु अस्तु, क्षम्यताम्। अधुना एते यत् कार्यं कुर्वन्तः सन्ति तत् कार्यम् अहमपि 98-90 वर्षे तत्रैव संस्थाने भूत्वा कुर्वन् आसम्। अहमपि भवत्सु एव एकः कार्यकर्ता, एकः संस्कृत अनुरागी एव अस्मि। अतः भवन्तः तथा किमपि न चिन्तयन्तु। मम मनसि केचन प्रश्नाः सन्ति, कदाचित् भवतां मनसि अपि स्युः। अहं प्रष्टुं शक्नोमि वा? अस्तु, भवन्तः यत् वदन्ति यत् संस्कृतभाषा इतः पूर्वं वयं कदापि न पठितवन्तः। पश्यन्तु, यः कुत्रापि गत्वा संस्कृतं न पठितुं शक्नोति, तदा उत्तर प्रदेश संस्कृत संस्थानं चिन्तयति, ओ आप नहीं आ सकते तो हम आपको घर पे आके पढ़ाएंगे। ऑफलाइन मास्तु ऑनलाइन आगत्य पाठयामः। आपके पास समय का अभाव है, चिंता नास्ति। आपको जो समय अच्छा लगेगा, सुबह 6 बजे, 7 बजे, रात को 10 बजे, वयं तदा एव संस्कृतं किं कुर्मः, पाठयामः। कारणं किम् अस्ति? वयं सर्वे कुत्रापि वृत्तिं कुर्वन्तः स्मः। अतः समयस्य अभावकारणात् एव वयं भाषां ज्ञातुं न शक्नुमः। मुझे बताइए, आप जिस परिवेश में रहते हैं वहां आप कोई ना कोई भाषा सीखते हैं, बोलते हैं। केचन आंग्लं वदन्ति, केचन उत्तर प्रदेशे या हिंदी भाषां वदन्ति। अहं राजस्थाने अस्मि चेत् राजस्थानी वदन्ति। तर्हि तस्यापि किमपि शिक्षणं भवति वा? यः बालः जन्म स्वीकरोति तदारभ्य तस्य एवं भवति यत् ओ एक शिविर चलाएंगे इसके लिए, ये फिर उसके बाद में राजस्थानी बोलेगा, ये हिंदी बोलेगा या अंग्रेजी भाषा में बात करेगी। एतादृशी कापि स्थितिः भवति वा? कोऽपि प्रशिक्षणं कारयन्ति, माता चिन्तयति, ओ अधुना एतस्याः जन्म अभवत्, अधुना अहं कमपि शिक्षकम् आह्वयामि, एतस्य प्रशिक्षणवर्गं कारयामि, सम्भाषणशिबिरं कारयामि। भवति वा तत्?
वदन्तु किञ्चित्। न महोदय। न वदति, न भवति तथा। कारणं किम् अस्ति? सः केवलम् अस्माकं या भाषा अस्ति तां भाषामेव शृणोति। अनन्तरं समयेन शनैः शनैः अभ्यासेन सः प्रयासं कृत्वा तामेव भाषाम् एव सः वदति या सा वदति, बालः वदति। कारणं किम् अस्ति? तत्र एकं वातावरणं निर्मितम् अस्ति यत् सर्वे ये तस्य परितः ये जनाः तं परितः ये जनाः सन्ति ते सर्वदा यां भाषां वदन्ति तां भाषाम् एव सः या सा सर्वदा वदति। तर्हि संस्कृतस्य किं कारणम् अस्ति यत् अधुना जनानां मुखे भाषा नास्ति। किन्तु अवसरं दत्तवान् अस्मि, वदन्तु एकवारं। भवन्तः सर्वे प्रतिक्रियां दातुं शक्नुवन्ति। हम एक बात आप समझिएगा, मैं भाषण देने के लिए नहीं आया हूं, मैं कोई भाषण देने वाला नहीं हूं। अहम संस्कृत सेवकः अस्मि। यथा भवतां स्थितिः अस्ति तथैव मम स्थितिः अस्ति। एवमेव चिन्तयतु, अस्मासु एकः अस्ति एष, है ना, बौद्धिकदातार अधिकारी एवं किमपि नास्ति। चर्चा कर्तुं यत् वयं अधुना एष अस्माकं बीजारोपणम् अस्ति। एतत् संभाषण शिबिरम् अस्माकं बीजारोपणम् अस्ति संस्कृत भाषणस्य। एतत् अंतिमं नास्ति, यहाँ हमारी रुचि उत्पन्न हो रही है। इसके बाद हम और अभ्यास करेंगे। विभिन्न विभिन्न जो प्रकल्प है उत्तर प्रदेश संस्कृत संस्थान के द्वारा चलाए जा रहे हैं। अन्याः याः संस्थाः सन्ति यह प्रकल्पाः चालिताः सन्ति। हम वहां जाकर के क्या करेंगे? संस्कृत सीखेंगे, संस्कृत बोलेंगे। संस्कृत के प्रति अस्माकं या गति अस्ति तस्य इतोपि सुदृढं वयं करिष्यामः। अतः पश्यन्तु, जनाः वदन्ति संस्कृत जन भाषा आसीत्, संस्कृत देव भाषा है, संस्कृत जन भाषा है। भाई, देवताओं को मैंने तो देखा नहीं, मैं कैसे मान लूं कि संस्कृत देव भाषा है? मन में प्रश्न तो होगा। कोई बताएगा मुझे? भाई, सुना है सभी ने कि संस्कृतम देव भाषा आसीत्, संस्कृत सर्वासाम भाषाणाम जननी आसीत्, सभी भाषाओं की जननी है। कारणं किम्? कोऽपि वदति वा? या एवमेव तत्र सत्रे मनीष महोदय आगतवान् अस्ति आसीत्, स उक्तवान् संस्कृत देव भाषा अस्ति, संस्कृत सर्वासा भाषाणां जननी अस्ति। ओ, स महोदयेन उक्तम् अस्ति, तर्हि अहमपि अन्यं वदामि। उन्होंने कहा है, उन्होंने सही कहा होगा। क्या मन में कभी जिज्ञासा आई है कि हम इन चीजों को जानें? क्या ये सत्य बात है? जना कथम विश्वसन्ति? कोऽपि वदति वा संस्कृत देव भाषा कथम अस्ति? हमको कैसे पता चलेगा? पहले संस्कृत सब बोलते थे। हाँ, ज्योत्सना भगिनी वदति। संस्कृत भाषायाम् एव अस्माकं वेद पुराण उपनिषदाः सन्ति। अतः तद्देव भाषा इति वयं सर्वे जानीमः। उत्तमं, बहु शोभनम्। अन्य कोऽपि? दाससाहित्याः सर्वे संस्कृतभाषायामेव लेखनीयम् आसीत् खलु? अस्तु, शोभनं। तर्हि पश्यन्तु, अधुना यदि वयं पश्यामः, मुझे बताइए कि सबसे ज्यादा जो पत्र लिखे जाते हैं, जो समाचार पत्र आते हैं, या फिर जो किताबें लिखी जा रही हैं, उनका माध्यम क्या है? या तो हिंदी भाषा है, या अंग्रेजी भाषा है, या हम विभिन्न विभिन्न प्रदेशों में देखें तो वहां की जो मातृभाषा है उनमें प्रकाशित होते हैं। सबसे ज्यादा जो हो रहा है हिंदी या अंग्रेजी भाषा में। कारणं किम् अस्ति? तस्य पठितारः अधिकाः सन्ति। अधुना वर्तमान समय अहम हिंदी भाषां जानामि, तर्हि अहम आंग्लस्य तो पत्रं न पठामि, आंग्लस्य पुस्तकं न पठामि, तस्य हिंदी भाषया एव अनुदितं यत् अस्ति तदेव पठामि।
अतः आङ्ग्लजनं य अस्ति स आङ्ग्लभाषया पठति, या अन्यभाषया जनः अस्ति स अन्यभाषां पठति। यस्य प्रचलनम् अधिकम् अस्ति तस्मिन् एव ग्रन्थाः लेखनीयाः, एषा नियमः अस्ति। संस्कृत ऐसा नहीं है कि संस्कृत की किताबें नहीं लिखी जा रही हैं, संस्कृत भाषा में पत्र पत्रिकाएं नहीं आ रही हैं, बहुत से समाचार पत्र आज भी आ रहे हैं, लेकिन उसका उतना प्रचार नहीं है, उतनी प्रतियां नहीं बिकती हैं। कारणं किमस्ति? संस्कृत भाषायाः पठितारः न्यूनाः, अतः सा स्थितिः अस्ति। किन्तु वयं प्राचीनकालं पश्यामश्चेत् यत्किमपि ग्रन्थं, यः कः अपि ग्रन्थः अस्ति, ये कोऽपि रचना अस्ति, सा कां भाषायां लिखिता अस्ति। यथा महोदया उक्तवती अधुना कि वेद पुराण है ना, अस्माकं यः साहित्यम् अस्ति, रामायणं महाभारतं पुराणम् उपनिषद इत्यादयः कां भाषायां लिखिताः सन्ति? संस्कृतभाषायां। संस्कृतभाषायां। अधुना पश्यन्तु, यदि कोऽपि संस्कृतं जानाति एव न तस्मिन् समये, तर्हि किमर्थं संस्कृतस्य लेखनं कृतवन्तः संस्कृतेन? तर्हि एकः विशिष्टः अस्ति यत् उस समय संस्कृत लोक भाषा थी, जन भाषा थी, इसीलिए सारे ग्रंथ किस भाषा में लिखे जा रहे थे? संस्कृत भाषा में लिखे जा रहे थे। किंचित् स्पष्टम् अस्ति? यत् संस्कृतं पूर्वं जनभाषा आसीत्, तस्य किमर्थं कथं वयं वक्तुं शक्नुमः? हाँ, अब कोई आपसे पूछे कि संस्कृत जनभाषा थी, कैसे कह सकते हैं आप? आपने प्राचीन काल थोड़ी देखा है, सुनाई तो है, किंतु एतत् अस्माकं प्रमाणम् अस्ति। द्वितीयं महोदय, जी महोदय, अहं चिन्तयामि संस्कृतभाषणेन प्राणायाम श्वासः अपि सम्यक् भवति। सम्यक् अस्ति वा? सत्यं सत्यम्। अधुना तस्मिन् विषये अहम् आगच्छामि, चिन्तयतु। पश्यन्तु, संस्कृतं केवलं भाषा नास्ति, संस्कृतम् अस्माकम् आदर्श या जीवन पद्धतिः अस्ति तस्य अपि पोषणं करोति। यदा भवन्तः पश्यन्तु, अधुना वर्तमानसमये यस्य प्रामुख्यम् अस्ति आयुर्वेदं, यदा महोदया उक्तवती आसीत्, डॉक्टर महोदया, कि अधुना अहम् एलोपैथी इत्यस्य उपचारं कुर्वती आसम्, किन्तु अधुना अहं सम्भाषणं पठित्वा आयुर्वेदस्य अपि ज्ञानं करोमि। अनन्तरं ये ग्रन्थाः सन्ति आयुर्वेदे लिखिताः, तेषामपि अहम् अध्ययनं कृत्वा अधुना तस्य अपि अनुकरणं करोमि, तस्य अपि पालनं करोमि। कारणं किमस्ति? आयुर्वेदस्य ये ग्रन्थाः सन्ति, मूलग्रन्थाः सन्ति, ते कस्यां भाषायां लिखिताः सन्ति? संस्कृत भाषायां। उसके अनुवाद, अभी आप आजकल चैट जीपीटी का जमाना आ गया, कोई भी श्लोक लिखें वो अपने हिसाब से उसका अर्थ देकर दे देगा आपको, व्याख्या उसका। अब उसका सही अर्थ है कि नहीं है, वो तद शुद्धम अस्ति नास्ति वा? आपने सुना होगा ना, कि संस्कृत हिंदू परंपरा में तो 33 करोड़ देवी देवता हैं। सुना होगा ना, 33 कोटि, 33 करोड़, इतने सारे देवी देवता। अरे भाई, 33 करोड़ नहीं है, 33 कोटि, यानी 33 प्रकार के। तर्हि कोटि इत्यस्य या अनुवादं कृतवान् अस्ति तस्यापि दोषः नास्ति। स हिंदी भाषायां कोटि इत्यस्य अर्थः करोड़ इति पठितवान् अस्ति, कोटि इत्यस्य करोड़ अपि भवति, किन्तु कोटि इत्यस्य प्रकारः एकः शब्दः इतोपि भवति। अवगमनं भवति? तर्हि यः अनुवादं करोति तस्य मानसिकता कीदृशी अस्ति तद् न। वयं मूलं यदि पठामश्चेत् अस्माकं मूलसंस्कृतिः अस्ति, तस्य अस्माकं ज्ञानं भवति। पश्यन्तु, वर्तमानसमये आयुर्वेदस्य युगम् अस्ति, या भविष्ये आगमिष्यति, निश्चयेन आगमिष्यति। द्वितीयं सङ्गणकं। सङ्गणकं तु अस्माकम् अधुना एवम् अस्ति, भोजनम् अनन्तरं पूर्वं टेक्निकल, यत् मोबाइल भवतु वा लैपटॉप भवतु, तर्हि लैपटॉप इत्यस्य सङ्गणक इत्यस्य लघुरूपं तद् अस्माकं हस्ते अस्ति। यत् वयं सर्वदा वदामः एतत् मोहिनी यन्त्रम् अस्ति, ये स्वकीय जादूम् अस्माकम् उपरि स्थापितवान्। पहले उठ करके हम, जब हमारी जो परंपरा थी, अस्माकं परंपरा किं कथयति? वयं प्रातः काले जागरणं कुर्मः,
जागरणानन्तरं सर्वप्रथमं किं कुर्मः? हस्तं दृष्ट्वा वदामः कराग्रे वसते लक्ष्मी, करमध्ये सरस्वती, करमूले तु गोविन्दः, प्रभाते करदर्शनम्। वयं करदर्शनं कुर्मः। अनन्तरं यदा वयं भूमिस्पर्शं कुर्मः चेत् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। यत्किमपि कार्यं कुर्मः तत्कृते अस्माकम् एकः मन्त्रः अस्ति। तत्कृत्वा वयं मन्त्रस्य उच्चारणं कुर्मः। भोजनं कुर्मस्तदा ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनं। तद् बहुविधानि मन्त्राणि सन्ति। विद्याध्ययनं कुर्मश्चेत् सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। यत्किमपि कार्यं कुर्मः तस्य तस्मात् पूर्वं किम् अपेक्षितम् अस्ति? अस्माकं मन्त्राः सन्ति। यथा मन्त्रोच्चारणं निश्चितम् अस्ति संस्कृतभाषायां, किन्तु तस्य वयम् अभिप्रायमपि ज्ञास्यामः। तत्र तत् अभिप्रायमपि जानीमः यत् एतस्य मन्त्रस्य कः अर्थः अस्ति, किमर्थं वयम् एतस्य उच्चारणं कुर्वन्तः स्मः, क्यों पढ़ रहे हैं हम। अस्माकं गृहे प्रातः काले सायंकाले व यदा कदापि यः पूजा पाठ कार्यं है ना, पूजा पाठ कार्यं भवति तदा कस्य मन्त्राणाम् उच्चारणं भवति? संस्कृत भाषायाः मन्त्राणाम् एव उच्चारणम् अस्ति। मन्त्राणि सन्ति, क्षम्यतां, केषां भाषायां सन्ति? संस्कृत भाषायां सन्ति। अतः अहं संस्कृतेन वदामि। किमर्थं? भवन्तः अवगच्छन्ति तदा। अगर आप संस्कृत नहीं समझेंगे तो फिर क्या होगा? मैं संस्कृत में बोलूंगा, बताइए। अभी संस्कृतेन अहं भाषणं कुर्वन् अस्मि, अहं चर्चां कुर्वन् अस्मि। कारणं किं तस्य? भवन्तः अवगच्छन्ति, आप समझ रहे हैं मैं क्या कह रहा हूं। मेरी भाव जो है कि भाषा अस्ति भाव प्रकटनम, विचाराणां प्रकटनम एव भाषा। मैं अपने विचार आप तक पहुंचा रहा हूं, आप आपके विचार मुझे पहुंचा रहे हैं, तो ये आपस में जो हमारा कम्युनिकेशन है सा एव भाषा अस्ति। अब कम्युनिकेशन किसी भी माध्यम से हो सकता है। अहं संस्कृत माध्यमेन कुर्वन् अस्मि। कारणं किम् अस्ति? भवन्तः संस्कृतं जानन्ति, अतः अहं संस्कृतेन वदामि। वयं देवानाम् अर्चनां कुर्मः, कस्यां भाषायां कुर्मः? यः मन्त्र कमपि मन्त्रं वयं स्वीकुर्मश्चेत् तद् किं भवति? संस्कृत भाषायां। तदा एकं द्वितीयः विषयः आसीत् मम देवभाषा अस्ति इति। तर्हि देवानाम् अवगमनम् अस्ति। देवाः संस्कृत भाषां जानन्ति, देवाः संस्कृतम् अवगच्छन्ति। अतः वयं संस्कृतेन यः मन्त्रां वदामः तत्र प्राप्नोति ते स्मरन्ति। अतः संस्कृत देवानाम् अपि भाषा आसीत्, अस्ति अपि। वयं विद्यालये पठामः। पश्यन्तु, यदा अहं महाविद्यालये पठन आसम, विद्यालय महाविद्यालय, तब मुझे संस्कृत का स भी नहीं आता था। सबसे ज्यादा बार मैंने संस्कृत में खाई कक्षा 6 में। शब्द रूप धातु रूप याद नहीं होते थे। आचार्य आगच्छति, उत्तिष्ठतु, राम शब्दस्य रूपाणि श्रावयतु। अरे भाई, सब पूछ रहे हो या डरा रहे हो? है ना? तथा स्थिति आसीत्। अतः बहु अधुना तो मारना अलाउ नास्ति, है ना। पश्यन्तु, अहं मध्ये मध्ये आंग्ल शब्दानां हिंदी शब्दानां योजनं करोमि। प्रारंभिक समये वयं यदा संभाषणे निरता भवामः, चिंता नास्ति, शुद्धम् अस्ति अशुद्धम् अस्ति, बिल्कुल भी चिंता नहीं करनी है। अहम एकमपि शब्दं वदामि, संस्कृतेन वदामि। सही है गलत है उसका निर्णय बाद में कर लेंगे। पर्वस्य नहीं होता, पर्वणः होता है, बाद में देख लेंगे, किंतु वदामः। तेन किं भवति? अस्माकं भाषण प्रक्रिया भवति। अहं वदामि आयुर्वेदस्य युगम् अस्ति, संगणकस्य युगम् अस्ति, योगस्य युगम् अस्ति। अधुना तो योगा
भवती न विश्व योग दिवस अपि सर्वे आयोजनं कुर्वन्ति। गीतायाः युगम् अस्ति, भगवद्गीतायाः, श्रीमद्भगवद्गीतायाः युगम् अस्ति। यदि वयं पश्यामश्चेत् एतेषां सर्वेषां मूलं किम् अस्ति? आयुर्वेदं पठनीयं चेत् संस्कृतं पठनीयम्। संगणकस्य ज्ञानं भवति संस्कृतस्य, यत् कारणं किम् अस्ति? अधुना पश्यन्ति भवन्तः टाइपिंग इत्यादिकमपि कुर्वन्ति चेत् संस्कृत ऑप्शन अस्ति, ट्रांसलेशन अस्ति, तत्रापि संस्कृतम् आगतम् अस्ति। AI टूल यत्र अस्ति तत्रापि संस्कृतम् अस्ति। अधुना भवन्तः संस्कृत हिंदी, हिंदीतः संस्कृतम् अनुवादं कर्तुं शक्नुवन्ति। आप उसको बोलिएगा संस्कृत के बारे में, वो आपको चैट जीपीटी जो है एक अच्छा खासा कंटेंट आपके पास प्रोवाइड करवा देगा। अधुना तावत् नास्ति, तस्य कारणम् अस्ति यत् अधुना कार्यं चलन् अस्ति। यहाँ देहल्यां तस्य एका संस्था अस्ति, स कार्यं कुर्वती अस्ति, वयमपि तत्र संलग्नाः स्मः। या अनुवादं वाक्यानाम् अनुवादं कृत्वा तत्र तत्तु स्वयं न करोति, हम जो इनपुट उसको देंगे वही हमको क्या करता है, आउटपुट करता है। तर्हि पश्यन्तु, वयं यः ज्ञानं भवति, अहं मातृभाषायाः उदाहरणं प्रारम्भिके दत्तवान् अस्मि, यत् बालः यां भाषां शृणोति तामेव भाषां स वदति। यतोहि किम् अस्ति, तस्य वातावरणं तथा अस्ति। वर्तमानसमये संस्कृतस्य वातावरणं नास्ति, अतः अस्माकं यः समीपे यः कोऽपि वदति अन्यान् भाषान् स वदति, संस्कृतभाषयितारः न्यूनाः सन्ति, अतः अस्माकं मुखे संस्कृतं नास्ति। किन्तु अधुना भवन्तः अत्र आगत्य संस्कृतेन सम्भाषणम् अधीतवन्तः, चर्चां कृतवन्तः, यः शिक्षकः शिक्षिका वा पाठयति सा अपि संस्कृतं वदति। वयमपि यत्किमपि वदामः अत्र कक्षायां, तर्हि प्रयासं कुर्मः, शुद्धम् अशुद्धं द्वितीयः विषयः अस्ति, अपरः विषयः अस्ति। तत्र किमस्ति, वयं चिन्तयामः यत् संस्कृतेनैव अस्माकं चिन्तनं भवतु। पश्यन्तु, भाषायाः कोई भी भाषा हमको सीखनी, उसके 4 प्रकार होते हैं, जिसे हम कौशल कहते हैं। सर्वप्रथम भवति श्रवणम, द्वितीयं भवति भाषणम, तृतीयं भवति पठनम, चतुर्थं भवति लेखनम। सुनना, बोलना, पढ़ना और लिखना। विद्यालय में हमारे को अंतिम जो 2 कौशल हैं उनके ऊपर काम करवाते हैं, पढ़ना और लिखना, पढ़ना और लिखना। लेकिन उत्तर प्रदेश संस्कृत संस्थान एकं संकल्पं स्वीकृतवान् अस्ति यत् पढ़ना लिखना विद्यालय महाविद्यालये कारयति, सुनना बोलना वयं कारयामः, तेन संस्कृत जनभाषा भविष्यति। गीतमपि अस्ति अस्माकं, ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः, सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं नहि गणयाम। कृते प्रयत्ने किं न लभेत, एवं सन्ति विचारा, धीर भगीरथ वंशोऽस्माकं, वयं तु कृतनिर्धारा, वयं तु कृतनिर्धारा। तर्हि वयं ग्रामं ग्रामं गच्छामः, किमर्थं गच्छामः? संस्कृत शिक्षां यच्छामः। तर्हि तदेव कार्यं, तदा लक्ष्यं स्वीकृत्य संस्कृत संस्थानं ग्रामं ग्रामं गच्छति। नगरं किं, ग्रामस्य एक यत् भवति न, ग्रामे अस्माकं यत्र लघु स्थानं भवति तत् धाणी इत्यादिकं वदामः, यत् प्रति गृहं गच्छति। वयं विश्वे कुत्रापि भवामः, अत्र उपविश्य स्वकीय समयानुगुणं वयम् अत्र आगत्य पठामः। एवं प्रकारेण एव बहव्यः संस्थाः सन्ति। संस्कृत संभाषण की जो दृष्टि लेकर आए, सबसे पहले संस्कृत भारती एक संस्था अस्ति। पद्मश्री डॉक्टर चमुकृष्ण शास्त्री महोदय के मन में आया था कि लोग संस्कृत को मृत भाषा बोलते हैं, ते सम्यक नास्ति। संस्कृत मृत भाषा न, संस्कृत अमृत भाषा अस्ति। संस्कृत अस्माकं मूलम् अस्ति। वयं विश्वस्य सद्भावं चिन्तयामः। कोई भाषा में इस तरह की बात नहीं करते। हम कब बात करते हैं कि वसुधैव कुटुंबकम, संपूर्ण पृथ्वी ही हमारा संसार है। हम केवलम अस्माकं गृहस्य पार्श्वे एव न भवामः। ये मेरा भाई है, ये मेरी बहन है, ये मेरे पिता है, ये मेरी माता है, यहाँ तक सीमित नहीं है। समग्रं विश्वं चिन्तयामः। वसुधैव कुटुंबकम इति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः।
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःख भाग् भवेत्। तरी सर्वे संतु सर्वे भवन्तु सुखिनः, यानी सभी सुखी हो, मैं ही नहीं, पूरा विश्व सुखी हो, सभी जगह शांति रहे, ऐसी कामना हम प्रतिदिन करते हैं। हम कुत्रचित विस्फोटम इत्यादिकं न कारयामः। विश्वं समग्रं विश्वं शान्तिं प्रति गच्छेत्, तद् अस्माकं चिन्तनम् अस्ति। पश्यन्तु, अधुना यः गीतम्, अधुना द्वित्रीणि गीतानि अत्र गीतानि सन्ति। स्वागतगीतम् आसीत्, शूरा वयम् इति गीतम् अस्ति, तर्हि बहु उत्तमं गीतम् अस्ति। अधुना अस्माकं ये NEP 2020 अस्ति, भवन्तः कदाचित् पठितवन्तः, सर्वे श्रुतवन्तः तस्य विषये। तत्र नूतनानां पुस्तकानां निर्माणं जायमानः अस्ति। NCERT तस्य प्रकाशनं करोति। तत्र यह स्थिति अस्माकम् आसीत्, यह शिक्षक ताड़यति, सुनाओ धातु रूप सुनाओ, सुनाओ शब्द रूप सुनाओ, और नहीं आता था तो मार पड़ती थी, तथा न। अधुना किञ्चित् रुचिकरं, भवन्तः अत्र कदाचित् रुचिकरं रूपेण एव पठितवन्तः, इति बहु उत्तमतया पाठयन्ति, बहु उत्तमतया पाठयन्ति। कारणं किमस्ति, मम व्यक्तिगत परिचयः अस्ति। अहमपि तत्र तस्मिन्नेव संस्थाने पूर्वं 2018, 19, 20 तक मैंने तत्रैव कार्यं कृतवान् आसम्। अधुना ऑनलाइन प्रक्रिया अस्ति, अहम् ऑफलाइन यदा आसीत् तदा तत्र आसम्। तर्हि अहं जानामि, व्यक्तिशः जानामि, बहु उत्तमतया एते पाठयन्ति। गीतानि बहु महत्वपूर्णानि सन्ति। आप संस्कृत के गीत सुने, भाषा मुखे कदा आगमिष्यति यावत् भवन्तः श्रवणं न कुर्वन्ति। कंप्यूटर भवति, यावत् भवन्तः इनपुट न ददति तावत् आउटपुट न आगच्छति। कंप्यूटर में जब तक हम कुछ कमांड नहीं देंगे, उसको इनपुट नहीं करेंगे, तब तक आउटपुट देगा क्या वो हमें? न ददति। तथैव यावत् वयम इनपुट न कुर्मः, ये भी हमारा संगणक ही है, मस्तिष्क ही है, सीपीयू यही है हमारा, अस्ति नास्ति वा? अस्ति। तर्हि यावत् वयम इनपुट न कुर्मः, यानी यावत् वयम श्रवणं न कुर्मः तावत् भाषणं न भवितुं शक्नोति। बहुत अच्छे किसी ने कहा है कि अगर आपको अच्छा वक्ता बनना है तो उसके लिए सबसे पहले अच्छा श्रोता बनना पड़ेगा, और अच्छा लेखक बनना है तो उसके लिए आपको अच्छा पाठक बनना पड़ेगा। अगर बहुत अच्छा लिखना चाहते हैं तो आपको बहुत सारी किताबें पढ़नी पड़ेगी, और बहुत अच्छे से बोलना चाहते हैं तो पहले आपको सुनना पड़ेगा। महोदय, सुनने के लिए क्या करें? तो सुनने के लिए बहवः प्रकल्पाः सन्ति। वार्तावली, डीडी न्यूज इत्यस्य एकः प्रकल्पः अस्ति, वार्तावली। गूगल कुर्वन्तु, मिलति तत्र। तत्र अर्धहोरात्मकं कार्यक्रमः, एकहोरात्मकं कार्यक्रमः भवति, संस्कृतेनैव भवति। गीतमपि भवति, समाचारः अपि भवति, उद्बोधनमपि भवति। तत् बहु उत्तमं कार्यक्रमः अस्ति। प्रतिदिनं वार्ताः कृत्वा, एक न्यूज यथा भवति न, न्यूज भवन्ति, तथैव वार्ताः, संस्कृते वार्ताः एकः प्रतिदिनं प्रातः 6:55 7:00 डीडी न्यूज उपरि आगच्छति। तर्हि वयं तत् शृणुमः। अपरं किमस्ति, भवन्तः किमपि गीतं लिखतु। अद्य एतादृशी स्थितिः अस्ति यत् फिल्मी गीतानि सन्ति। चलो, संस्कृत के गीत समझ में नहीं आ रहे, लेकिन फिल्मी गीत तो आपको आते हैं। छोटा सा बच्चा है जो भी क्या नाम है गुनगुनाता है। हम गीत तो हम सभी को अच्छे लगते हैं। वो अपि एतादृश अस्ति वा जो गीतं न शृणोति, अच्छे नहीं लगते? गीतं तत् किं भवति, समझ में आगच्छति न आगच्छति अपरः विषयः अस्ति, किन्तु नृत्यं बहु सम्यक्तया कुर्मः। टिङ्कू जिया किम् अस्ति एतस्य अर्थं किम् अस्ति, कोऽपि वक्तुं शक्नोति? ये बहूनि गीतानि सन्ति तादृशानि यत् अर्थं वयं न जानीमः, किन्तु तस्य श्रवणं कुर्मः, नृत्यं कुर्मः, आनन्दम् अनुभवामः। तथैव अधुना एकः बहु सम्यक्तया वार्तावली ततः एव प्रसारिता अस्ति। वहां प्रतिदिन प्रति सप्ताह एक गीत देते हैं, हिंदी गीत, और उसको संस्कृत में अनुवाद करना है। केवल शब्द बदलने हैं, लय उसकी वही रहेगी, शब्द वही रहे, मतलब भाषा बदलनी है, शब्द भी नहीं बदलने। यथा भवन्तः बहु परिचितं गीतं श्रुतवन्तः,
प्रतिपल मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वर्तां कथयान्याहं कम् तव मम मम तव इक प्राणः किं कुर्याम् भ्रमाणि नृत्यानि गायानि लिखानि तव कृते किं कुर्याम् शनैः शनैः मम जीवने आगच्छ शनैः शनैः मम हृदयं चोरय। इतत् बहु परिचितं गीतम् अस्ति, प्रायः सर्वे श्रुतवन्तः। अब मुझे बताना पड़ेगा कि कौन सा गीत है ये। ना महोदय, धीरे धीरे से धीरे धीरे अस्ति। अब आपको नहीं आता है, लेकिन आप अगर थोड़ी सी अपनी बुद्धि योजित करेंगे, वहां कह रहा है, क्या कह रहा है, शनै शनै। तो शनै शनै वहां गया, दूसरे गीत में क्या कर रहा है, धीरे धीरे। तो मन में विचार आ गया कि शनै शनै का मतलब धीरे धीरे होता है। अगला शब्द क्या है, मेरे, तो वहां पे आ रहा है मम, यानी मम का मतलब मेरा मेरी होता है। जीवने आगच्छ, जीवन में आना, यानी जीवन यानी जिंदगी में आना। तो जिंदगी को जीवन कहते हैं, आना को कहते हैं आगच्छ। तो वयम एवं प्रकारेण यदि संबंधः स्थापयामः तर्हि सम्यक्तया झटिति एव। अत्र किं भवति, श्रवणमपि भवति, भाषणमपि भवति। एनसीईआरटी की जो नई पुस्तकें आ रही हैं उसमें ये गीत बहुत इस बार लिया गया है। शूरा, ये जो अभी महोदया ने गाया था, ठीक है, किं नाम आसीत् तस्य, वैष्णवी जी अस्ति कदाचित्, है ना, वैष्णवी हाँ, शूरा वयं धीरा वयं वीरा वयं सुतराम्। एतत् यत् गीतमस्ति अधुना पाठ्यक्रमे अस्ति। संस्कृतभाषायाः विशिष्टम् अस्ति, अहम् उक्तवान् संगणकस्य भाषा अस्ति। यहाँ पे पहले कर्ता को बोलो, फिर कर्म को बोलो, फिर क्रिया को बोलो, ऐसा एव क्रमः नास्ति। पहले क्रिया को बोल दो, कोई दिक्कत नहीं है, कर्ता लास्ट में बोल दीजिएगा। यदि आंग्ल भाषायां वयं चिन्तयामश्चेत् यदा क्रमभङ्गः भवति वाक्यम् अशुद्धं, किन्तु अत्र अशुद्धता नास्ति। वाक्य के अर्थ में कोई प्रभाव नहीं पड़ेगा। एकं गीतम् अस्ति, श्वेता जी गीतवती वा कदाचित्, अत्र भवतां तत्र पाठ्यक्रमे अस्ति, कन्दुकेन क्रीडन्ति बालकाः। विद्यालयेषु वयं पठितवन्तः कदाचित्। एकं वाक्यम् अस्ति, बालकाः कन्दुकेन क्रीडन्ति। वाक्यम् अस्ति, बालक गेंद से खेलते हैं, ठीक है। अब अगर हम वाक्य बोल रहे हैं बालकाः कन्दुकेन क्रीडन्ति, एतत् सामान्य वाक्यम, किंतु इसके शब्दों को हमने आगे पीछे कर दिया, गीत बन गया। बच्चे मनोरंजन से पढ़ेंगे, कन्दुकेन क्रीडन्ति बालकाः, अधुना गीतम् अभवत्, पद्यम् अभवत्। तर्हि एतद् विशिष्टम् अस्ति। बात बहुत सारी करनी है, लेकिन समय की एक सीमा है। यावत् एते मां समयं दत्तवन्तः यत् 9 पर्यन्तमेव अस्ति, मम ध्यानमेव न गतवान्। अधुना ध्यानम् अहं पश्यन् अस्मि यत् 9 अधिकः समयः जातः अस्ति। तर्हि बहूनि विषयानि सन्ति। वयमपि तत्र संस्कृत प्रेरणार्थं सर्वे प्रायः किमपि किमपि कुर्वन्तः सन्ति। हमारी क्या भूमिका होगी, हमारा क्या योगदान रहेगा, उसको लेकर के भी आप क्या करें, संस्कृत के प्रति हम और क्या कर सकते हैं, संस्कृत हम कैसे सीख सकते हैं, संस्कृत जो शिविराभियान होता है उसमें हम कैसे, क्या नाम, हमारा योगदान हो सकता है, उसके बारे में हमको चिंतन करना है। ये निशुल्क संस्कृत संभाषण शिविरम अस्ति। आपसे कोई शुल्क नहीं ले रहे, आपकी सुविधा के अनुसार तत् कार्यं भवति। शुल्कं किम् अस्ति, भवन्तः अपि संस्कृत प्रति जनान् प्रेरयन्तु। जब हमारी जनगणना होती है वहां पे हम गर्व से कहें मम भाषा संस्कृतम अस्ति, मेरी भाषा संस्कृत है। अभी एक संसद में एक विषय आया था, आपको याद होगा, किसी सांसद महोदय ने कहा कि संस्कृत के ऊपर क्यों पैसा खर्च किया जा रहा है, सुना होगा आपने वो विषय। तर्हि किमर्थं स किमर्थम् उक्तवान् अस्ति, तस्य अपि कारणं वयमेव। वयं कदापि न विरोधं कुर्मः, कह दिया होगा, हमने किसी ने विरोध किया न कृतवन्तः। द्वितीयं स यः डाटा वदति, स जनगणना डाटा वदति, तत्र संस्कृतभाषितारः न्यूनाः सन्ति। यतोहि वयं न चिनुमः। मेरे परिवार की भाषा संस्कृत है, मम पत्नी पॉलिटिकल साइंस विषयं जानाति, संस्कृतस्य तत् किमपि नास्ति।
किन्तु सापि सम्भाषणं शिबिरं कृतवती। मम पुत्री अपि अधुना सार्धद्विवर्षीया एव अस्ति, किन्तु वयं सर्वदा यदि संस्कृतेन वदामः तदा सा अपि गच्छति गच्छति आगच्छति उपविशति खादतु ददातु स जानाति। किमर्थं वातावरण निर्माणं करणीयमस्ति। तर्हि विभिन्नानि शिबिराणि, यथा अस्माकम् एकं लक्ष्यम् अस्ति, दिल्ली में हम 1008 संभाषण शिविरों का आयोजन कर रहे हैं। 1008 संस्कृत संभाषण शिविरों का क्या किया है, हमने संकल्प लिया है। यदि भवत्सु कोऽपि देहल्यां वसति, भवतां कोऽपि परिचितः यदि देहल्याम् अस्ति, तर्हि स संस्कृत भारती इति वेबसाइट उपरि गत्वा तस्य पंजीकरणं कर्तुं शक्नोति। 23 अप्रैल से 4 मई तक ये 10 दिन का एक अखिल मतलब विशाल एक संभाषण शिविर होने वाला है। अलग अलग स्थानों पे अपने समय के अनुसार, ऑफलाइन, ये ऑनलाइन है, तत्र ऑफलाइन भवति। यः कोऽपि पठितुं शक्नोति इच्छति तत् कर्तुं भवन्तः शक्नुवन्ति। इदानीम् अनुमतिं यच्छामि। कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। किसी के कोई मन में जिज्ञासा हो, कुछ पूछना है, कुछ चर्चा करनी है तो बात कर सकते हैं। 2 मिनट का समय मिल सकता है श्वेता जी? अस्तु अस्तु अवश्यमेव। अस्तु। नमो नमः महोदय, भवान् कुत्र देहली नगरे कुत्र पाठयति? महोदय अहं देहल्यामेव, देहली एम्स् पार्श्वे अस्ति, तत्र पाठयामि। किन्तु भवन्तः यदा सम्भाषण निमित्तं कुर्वन्ति तर्हि संस्कृत भारती वेबसाइट अस्ति, तत्र भवन्तः स्वक्षेत्रं स्व अनुगुणं किं तत् स्थानचयनं समयचयनं कर्तुं शक्नुवन्ति। संस्कृत भारती कुत्र अस्ति देहल्यां? सम्पूर्ण विश्वे अस्ति संस्कृत भारती। धन्यवादः महोदय। अहमपि देहली नगरे निवसामि। अस्तु, तर्हि श्वेता जी से मेरे नंबर लेकर के, या जो भी आपके आचार्य हैं, आप बात कर सकते हैं मेरे से। अस्तु महोदय। या मामपि श्वेता जी महोदय से अंकान् प्रेषयतु। अस्तु, धन्यवादः महोदय। धन्यवादः। जी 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 जी। अन्यः महोदय किमपि अन्यः वेबसाइट अस्ति, तत्र वार्ता संस्कृते एव भवति, अहं श्रोतुम् इच्छामि। डीडी न्यूज उपरि गच्छतु महोदय, वार्तावली सर्च करोतु। अहं नोट् कृतम् अस्मि। अन्यः किमपि अस्ति महोदय? वार्ताः अपि, वार्तावली पृथक् अस्ति, वार्ताः भिन्ना अस्ति। अन्यः अस्माकं बहवः प्रकल्पाः सन्ति, संस्कृत भारत्याः अपि सन्ति, उत्तर प्रदेश संस्कृत संस्थानस्य अपि सन्ति। तर्हि वयं तत्र गत्वा अपि तस्य जॉइनं कर्तुं शक्नुमः। इतोपि भवन्तः संस्कृतस्य अभ्यासं कर्तुम् इच्छन्ति चेत् मम यूट्यूब चैनल अस्ति, तत्रापि बहूनि तत्र बह्व्यः सामग्र्यः अस्ति तत्र, ततः अपि भवन्तः कर्तुं शक्नुवन्ति। विजयश्री संस्कृत अकेडमी यदि भवन्तः सर्च कुर्वन्ति, विजयश्री संस्कृत अकेडमी, या है ना, तो वहां पे आपको बहुत सारी सामग्री, संभाषण का अभी हम एक अभियान चला रहे हैं यूट्यूब पर भी, तो उसमें भी आप क्या कर सकते हैं, ज्वाइन कर सकते हैं। तत्र वयम् इतोपि अभ्यासं कारयामः। विजयश्री संस्कृत अकेडमी इति अस्ति। इतोपि अपि महोदय डीडी न्यूज मध्ये सायं 7:30 वार्तावली अपि प्रसारयति। हाँ, भवति महोदय तत्र यदा कदा अहं पश्यामि। शोभनं। नहीं, भवन्तः किं कुर्वन्तु, कोऽपि यदि हिंदी भाषाया गीतम् अस्ति तत् लिखतु इन संस्कृत। संस्कृत में भी बहुत सारे गीत है भाई, बहुत सारे गीत। अब गीत सुनना स्टार्ट करें, श्लोक सुनना स्टार्ट करें, मंत्रों का उच्चारण सुनना स्टार्ट करें। एक बार आपके दिमाग में हनुमान चालीसा आप पढ़ते हैं, अब उसको देखकर याद करने की जरूरत है क्या? आगतमस्ति, एकवारं यदि मस्तिष्के आगच्छति तदा निश्चयेन वयं कदापि विस्मरणं न कुर्मः। अस्तु, इतोपि कुर्मः, अनन्तरम् अवसरः मिलति तदा। अधुना अनुमतिं यच्छामि। कारणं किमस्ति, अस्माकम् अपि अत्र यः शिक्षकाः पाठयितुं गच्छन्ति तेषां प्रशिक्षणवर्गः चलति। अधुना 9:00 मम तत्र प्राप्ति आसीत्, किन्तु भवतां सार्धं वार्तां कृत्वा अपि मम हिंदी भवति न, गदगद हो गया है ना, दिल गार्डन गार्डन अभवत्, तथैव मम स्थितिः अस्ति। तर्हि धन्यवादः। अस्माकमपि महोदय। अस्तु, धन्यवादः। धन्यवादः। महोदय उक्तवान् यत् ग्रामं ग्रामं
गच्छामः संस्कृतशिक्षां यच्छामः। इदानीं प्रचलति गृहे गृहे गच्छामः संस्कृतशिक्षां यच्छामः। इदानीं गृहे गृहे संस्कृतयोजना इदानीं प्रचलति, तेन वयं सत्यं। गृहे गृहे गच्छामः संस्कृतशिक्षां यच्छामः। अस्तु, इदानीं महोदयानां हृदयतः अहं धन्यवादं ज्ञापयामि। धन्यवादः। इदानीम् विषयः अग्रिमे नास्ति क्रमे महोदय। बहु सम्यक् समीचीनतया भवान् बोधितवन्तः। तन्निमित्तं तु अस्माकं परम्परा अस्ति एव अतिथीनाम् आगमनं, तस्य धन्यवादज्ञापनं। तो इदानीं धन्यवादज्ञापनाय अहं सविता भगिनीं निवेदयामि, कृपया अतिथीनां धन्यवादं करोतु इति। सर्वप्रथमं सञ्चालिका महोदयाय धन्यवादः। सर्वेभ्यो नमो नमः। सञ्चालिका महोदया मम कृते अवसरं दत्तवती, तस्यै धन्यवादः पुनः करोमि अहं। सरस्वती मातुः अनुकम्पया एव अस्माकं बौद्धिकसत्रे मुख्यवक्तृरूपेण अद्य समुपस्थिताः सन्ति। संस्कृतमातुः वरदपुत्रः एषः श्रीमान् मनीष दीक्षित महोदयः। एतेषां परं विदुषां राष्ट्रकल्याणाय सर्वदा तत्पराणां संस्कृत समुपासकानां महाभागानाम् अमृतोपम वचांसि श्रुत्वा वयं सर्वेपि आह्लादिताः धन्याश्च। एते महोदयाः अस्मिन् बौद्धिकसत्रे आधुनिकसमये भविष्ये च संस्कृतभाषायाः उपादेयताविषये सम्यक्तया बोधितवन्तः, येन सर्वेषां रुचिः संस्कृतभाषां प्रति भवेत्। एतस्य कृते महोदय संस्कृतवातावरणं निर्मातुम् अनेकान् प्रकल्पान् अपि दत्त्वा अस्मान् प्रेरितवन्तः। अतः महोदयानां कृते हृदयेन धन्यवादः। तथा च पुनः आगमनाय निवेदयामि यत् पुनः अग्रे अपि अस्माकं कृते भवतः सान्निध्यम् अवश्यमेव लब्धं भवेत् इति। धन्यवादः महोदय। सम्प्रति येन प्रेरणया एताः कक्षाः चलन्ति, अस्माकम् उत्तरप्रदेशसंस्कृतसंस्थानस्य निदेशक महाभागाः, तेषां महोदयानां धन्यवादं व्यवहरामि अहं। संस्थानद्वारा एव सञ्चाल्यमानाः अस्याः योजनायाः सर्वेक्षक महोदय भगवान सिंह चौहान महोदयाय अपि धन्यवादं ज्ञापयामि, यस्य एवमेपि अस्माभिः सह ये अहर्निशं संलग्नाः भवन्ति, सर्वदा अस्माकं प्रेरणारूपेण उपस्थिताः भवन्ति, तेषां प्रशिक्षण समन्वयकानां श्रीमन्तः धीरज मैथाणी महोदयानां कृते अपि धन्यवादं ज्ञापयामि। सह समन्वयकरूपेण अस्माकं सहयोगिनौ राधा भगिनी दिव्यरञ्जनौ च सोऽपि स्थित्या सत्रमिदम् अलङ्कृतः, तयोः धन्यवादं व्यवहरामि। अस्मिन् सत्रे सहयोगिरूपेण प्रतिभागं कुर्वती भगिनी, या सम्यक्तया अतिथिपरिचयं कारितवती डॉक्टर श्वेता वर्णवाल भगिन्यै अपि धन्यवादं करोमि। अस्य सत्रस्य या सम्यक्तया सञ्चालनं कुर्वती अस्ति अनीता वर्मा भगिनी, तस्याः कृते अपि बहु बहु धन्यवादाः। लौकिक मङ्गलाचरणरूपेण सरस्वती वन्दना प्रस्तुतवते शशाङ्क भात्रे धन्यवादाः। सत्रे अस्मिन् संस्थानगीतिकां प्रस्तुतवत्यै अनुष्ठा भगिन्यै धन्यवादं व्यवहरामि। स्वागतगीतं प्रस्तुतवत्यै किरण भगिन्यै अपि धन्यवादाः। कक्षागतं स्वकीयान् अनुभवान् सम्यक्तया प्रस्तुतवती स्वाति भगिनी, विदुषी भगिनी च, तयोः कृते धन्यवादाः। होलीविषयोपरि उक्तवत्यै हिमानी भगिन्याः कृते अपि धन्यवादं व्यवहरामि। अधुना बहु रुचिकरे मधुरे गीते श्रावितवतीभ्यां वैष्णवी स्नेहा भगिनीभ्यां धन्यवादाः। सत्रस्य अन्ते अधुना कल्याणमन्त्रम् अपि भविष्यति, अंकित भ्राता करिष्यति, तस्य कृते अपि पूर्वमेव धन्यवादम् अहं व्यवहरामि। एतस्य बौद्धिकसत्रस्य ये कारणभूताः भवन्ति अस्माकं मित्रप्रशिक्षकाः,
ये सत्रे आगत्य सत्रस्य शोभाम् अवर्धन्त तेषाम् अपि धन्यवादाः। अपि च अत्र ये प्रत्यक्षरूपेण उपस्थिताः अप्रत्यक्षरूपेण समुपस्थिताः सन्ति तेषां सर्वेषां संस्कृत उपासिकानां कृते अपि अहं धन्यवादं कृत्वा स्ववाणीं विरमयामि। जयतु संस्कृतं, जयतु भारतम्। अधुना सत्रमिदं सञ्चालिका महोदयाय पुनर्समर्पयामि। इदानीं कार्यक्रमस्य समापनाय अहम् अंकित महोदयां निवेदयामि, कृपया ध्येयमन्त्रं तथा शान्तिमन्त्रं कृत्वा अद्यतनस्य कार्यक्रमस्य समापनं करोतु। आं महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्। ओम शांति शांति शांति।